कामान् सम्पूरयिष्यामि मद्भक्तानां कलौ युगे इति प्रतिज्ञां कुर्वन्तं वेङ्कटेश्वरमाश्रये। आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। सभायामस्यां समवेताः अयिभो विद्वांसः सर्वेभ्यो वः नमांसि। तत्र सर्वे जानन्ति इष्टप्राप्त्यनिष्टपरिहारार्थं यः अलौकिकः उपायः ये अलौकिकाः उपायाः सन्ति तेषां प्राप्तिः अस्माकं वेदात् भवति इति। तत्र इष्टः नाम कः? इष्टप्राप्तिः इत्यत्र इष्टः नाम स्वर्गादिरूपफलानि एवञ्च तेषां साधनत्वेन यागादिः एतद्वयमपि वेदेनैव उपदिष्टमस्ति। तत्र बहवः सन्ति यागविशेषाः, तथापि ते प्रायः नित्यनैमित्तिककाम्यभेदेन विभज्यन्ते। तत्रापि पुनः श्रौतस्मार्तभेदेन च विभज्यन्ते। प्रायः तानि अग्निसाध्यानि भवन्ति। तत्र श्रौतकर्माणि श्रौताग्निषु एवञ्च स्मार्तकर्माणि गृह्याग्नौ च क्रियन्ते। तत्र नित्यानि कर्माणि संस्कारेषु परिगण्यन्ते। तानि च पाकयज्ञ हविर्यज्ञ सोमयज्ञभेदकानि 21 श्रूयन्ते। तत्र पाकयज्ञाः गृह्याग्नौ साध्यन्ते, एवञ्च हविर्यज्ञाः सोमयज्ञाश्च श्रौताग्नौ साध्यन्ते। तादृशकर्मणाम् आयतनभूतस्य अग्नेः परिग्रहणमेव आधानम् इति प्रसिद्धम्। तत्र अग्निं शास्त्रोक्तदिशा परिगृह्णन्ति, तदेव अग्न्याधानमिति व्यवह्रियते। श्रौते अग्निः 3 आयतनेषु तिष्ठति। तानि च आहवनीयायतनं, गार्हपत्यायतनं, दक्षिणाग्न्यायतनमिति। तत्र अग्निस्थापनात् पूर्वं कानिचन संभाराणि निधीयन्ते तेषु आयतनेषु। ते च हिरण्यादयः। ते एव अत्र संभारशब्दवाच्याः। तेषां प्रसङ्गः काण्वशतपथे प्रथमाध्याये प्रथमब्राह्मणे एव दृश्यते। तदधिकृत्य इदानीं किञ्चित् वक्तुमहं प्रयते। तत्र मम विषयस्तु काण्वशतपथे अज्ञाधानार्थं सम्भ्रियमाणानां संभाराणां प्रसङ्गः इति। तत्रादौ याज्ञिकाः आधानात् पूर्वस्मिन् नहनि सिद्धिविनायकपूजां मातृकापूजनम् आभ्युदैकञ्च कृत्वा ऋत्विजो वृणीय अरणिं यज्ञपात्राणि च परिगृह्य ब्रह्मोदनं पक्त्वा तत्र गर्तं कृत्वा घृतमापूर्य तेन घृतेन अक्ताः 3 समिधः अग्नौ आधाय तमोदनं ऋत्विभ्यः प्रयच्छन्ति। ततः जागरणम् अग्निधारणं च कुर्वन्ति। तत्र आधानदिने प्रातः गार्हपत्यायतने स्फ्येन स्फ्यं नाम तत्र कश्चन आयुधविशेषः, तेन उल्लेखनं कृत्वा गार्हपत्यायतने उल्लेखनं कृत्वा खड्गाकारः एवं खड्गाकारः एकः आयुधविशेषः, तेन उल्लेखादिकं कृत्वा पञ्चभूसंस्कारान् कृत्वा यजमाने अन्वारब्धे तं खरम् अभ्युक्ष्य हिरण्यं निधाय ऊषाभिः आखूत्कीर्णैः पांसुभिः शर्कराभिश्च क्रमेण वृत्तत्रयं सम्पादयन्ति। तत्र हिरण्यनिधानम् अन्ते इति विकल्पोऽपि वर्तते। अनन्तरम् उक्तरीत्या आहवनीय दक्षिणाज्ञायतनयोरपि याज्ञिकाः पञ्चभूसंस्कारान् कृत्वा एतान् संभारान् निदधति। तदनन्तरं तत्र अग्निम् आधास्यन्ति। एतेषां संभाराणाम् अज्ञायतनेषु निधानं भगवता कात्यायनेन श्रौतसूत्रे एवं विहितम्। स्थानमुल्लिख्य अभ्युक्ष्य अन्वारब्धे हिरण्यं निधाय ऊष आखूत्करान् निवपन्ति अन्तेषु शर्कराः इति। अर्थस्तु पूर्वोक्तरीत्या एव नाम तत्र क्रमः एवं रूपेण कर्तव्यः इति। तत्र काण्वशतपथे अयमेव विषयः आदौ आरभ्यते। तथा हि
स वै संभारान् संभरति यद्वा एनानित्थाच्चेत्थाच्च संभरति तदेव संभाराणाग् संभरत्वम् इति। नाम तत्र अयम् अर्थः एवं दृश्यते, सः अध्वर्युः संभारान् संभरति इति विधिः। अनन्तरं संभारपदनिर्वचनम् उच्यते यद्वा एनान् इत्यादिना। यतः एतान् वक्ष्यमाणान् उदक हिरण्यादीन् तत्तद्द्रव्यजातात् एकदेशान् संभरति समूहीकरोति, तस्मात् संभ्रियते इति संभारः इति व्युत्पत्त्या तेषां संभारपदवाच्यत्वम्। तेषां संभरणं किमर्थं कार्यम् इत्युच्यते। तदनन्तरं ब्राह्मणे स यत्र यत्राग्नेर्न्यक्तं भवति ततस्तत एनग् संभरति। अयमाशयः यस्मिन् यस्मिन् पदार्थे अग्नेः सम्बन्धि तेजः नक्तं नाम निलीनं भवति तस्मात् सर्वस्मादपि संभरणं कार्यम् इति। अनन्तरं तेषां संभरणेन प्रयोजनम् उच्यते। तथा हि यशसेव त्वदेनग् समर्धयति पशुभिरिव त्वन्मिथुनेनेव त्वदेनं प्रजननेन समर्धयति संभरग्स्तस्माद्वावसंभारान् संभरति इति। अयमाशयः अत्र वस्तुतः अस्मिन् वाक्यचतुष्टयमस्ति अत्र। तथा हि यशसेव त्वदेनं समर्धयति इति एकं वाक्यम्, अनन्तरं पशुभिरिव त्वत् इति द्वितीयं वाक्यं, मिथुनेनेव त्वदेनं प्रजननेन समर्धयति संभरन् इति तृतीयं वाक्यं, तस्माद्वा संभारान् संभरति इति चतुर्थं वाक्यं। तत्र तृतीयवाक्ये अन्ते संभरन् इति पदं यदस्ति तत् उपरितनवाक्ययोरपि सम्बध्यते, त्रयाणां वाक्यानां शेषत्वेन अन्ते श्रुतत्वात्। एवञ्च प्रथमवाक्ये एनं समर्धयति इति पदद्वयं द्वितीयवाक्ये अपि सम्बध्यते। तेन प्रथमवाक्यम् एवं भवति यशसेव त्वदेनं समर्धयति संभरन् इति। अयमाशयः हिरण्यं संभरन् नाम तस्मिन् आयतने हिरण्यसंभरणेन तत्र आधास्यमानस्य अग्नेः आधास्यमानम् अग्निं यशसा इव समर्धयति इत्यर्थः। नाम हिरण्यम् अग्नेर्यशोरूपमिति अग्रे निरूपयिष्यते। तादृशम् अग्निं यः तादृश अग्नेः आराधकस्य यजमानस्यापि यशोरूपफलं भविष्यति इति अत्र अर्थः गम्यते। अनन्तरं द्वितीयवाक्यमस्ति पशुभिरिव त्वदेनं समर्धयति संभरन् इति। ऊषान् नाम ऊषाः इति कश्चन क्षारमृत्तिका विशेषः, तान् संभरन् एनमग्निं पशुभिः इव समर्धयति इत्यर्थः। नाम ऊषाणां पशुरूपत्वम् अग्रे निरूपयिष्यते, अतः तयोः सम्बन्धः उच्यते। एवञ्च तृतीयवाक्यं मिथुनेनेव त्वदेनं प्रजननेन समर्धयति संभरन् इति। अयमाशयः उदकं संभरन् नाम तत्र अज्ञायतने उदकं संभरति आदौ, उदकं संभरन् एनमग्निं मिथुनेन प्रजननेन समर्धयति इत्यर्थः। एतत् सर्वं पश्चात् खण्डिकासु विव्रियते। चतुर्थं वाक्यं तस्माद्वाव संभारान् संभरति इति। नाम एनमग्निम् उक्तरीत्या समर्धयितुं नाम सम्यक् समृद्धं कर्तुं संभारान् संभरति इति आशयः। अस्यां खण्डिकायां संभ्रियमाणेषु संभारेषु अग्नितेजः निलीनं भवति इति प्रतिपादितं। तदपि अग्रे प्रतिपदार्थस्य विवरणसमये अग्नितेजः कथं निलीनं दृश्यते इति उच्यते अग्रे। ते च उदकं हिरण्यं नाम ते संभाराः के इत्युक्तौ उदकं हिरण्यम् ऊषरमृत्तिका, तदेव मया क्षारमृत्तिका इत्युक्तं, तद् ऊषरमृत्तिका इत्यपि उच्यते। एवञ्च आखूत्कीर्णमृत्तिका, अनन्तरं शर्कराः इति तदपि कश्चन मृत्तिकाविशेषः। मृत्तिकया मिलित्वा तत्र नाम रायिल् द्रावाणः भवन्ति, ते एव अत्र शर्कराशब्दवाच्याः। प्रकृतप्रकरणञ्च एतेषां तत्रादौ अज्ञायतने अपामवोक्षणं विधीयते। तथा हि तदद्भिरवोक्षति सोपाग्संभारः इति। नाम अज्ञायतनेषु स्फेन उल्लिख्य ततः अद्भिरभ्युक्षणं क्रियते,
तद्याज्ञिकप्रसिद्धं तदपाम् अभ्युक्षणमेव अज्ञायतने अपां संभरणमिति ब्राह्मणे प्रतिपादितं। पश्चात् अपां संभरणेन प्रयोजनं किम् इति उच्यते। अन्नमु वा आपोन्नग्हि वा आपस्तस्माद्यदेहाप आगच्छन्त्यथेहान्नं जायतेन्नाद्येनैवैनमेतत् समर्थयति इति। आपः अन्नरूपं भवति, अतएव इह लोके आपः वृष्टिरूपेण यदा आगच्छन्ति तदा अत्र अन्नं जायते। तच्च तत्तत् प्राणिविशेषं प्रति तत्तदत्तुं योग्यं भवति। एवञ्च प्रकृते अज्ञायतनेषु अपां संभरणेन तत्र आधास्यमानम् अग्निम् अन्नाद्यं करोति इति अर्थः। वस्तुतः इदं प्रकरणमस्ति संभाराणां प्रशंसा प्रकरणम्। अतः अत्र संभाराणां विशेषः एव उच्यते। वस्तुतः एते सर्वेपि गुणाः अग्नौ एव सन्ति, तथापि अत्र प्रकरणवशात् संभाराणां प्रशंसा क्रियते इति कृत्वा एतद्वशात् नाम संभारवशादेव अग्नौ तानि गुणानि समृद्धानि भवन्ति इति प्रतिपाद्यते। वस्तुतः अग्नौ एव तानि गुणानि सन्ति, किन्तु संभाराणां प्रशंसा इति कृत्वा एवं प्रतिपाद्यते इति ज्ञातव्यम्। एवञ्च अग्निगतस्य अन्नाद्यत्वरूपगुणस्य जलाभ्युक्षणेन वृद्धिं प्रापयति इत्यर्थः। तेन तादृशस्य अग्नेः आराधनेन यजमानोऽपि अन्नाद्यरूपं फलं प्राप्नोति इति गम्यते। तत्र उदके अग्नितेजः निलीनं भवति इति प्रसिद्धमेव। अत एव सम्प्रति लोके जलात् विद्युत् उत्पादनम् इत्यादिकं क्रियते। एवञ्च विद्युतः अग्निरूपत्वं तार्किकप्रसिद्धम्। अत एव संग्रहे उच्यते अबिन्धनं दिव्यं विद्युदादि इति। तेन विद्युत् अग्निरूपमिति ज्ञायते। जलात् विद्युत् उत्पद्यते इति कृत्वा जले अग्नितेजः निलीनं भवति इत्यपि ज्ञायते। तेन इदानीं नाम सम्भ्रियमाणस्य जलस्य अग्निसम्बन्धित्वम् अत्र अस्माभिः ज्ञातुं शक्यते। एवञ्च अन्नाद्यहेतुत्वेन अपां संभरणं प्रशस्य सम्प्रति मिथुनरूपेण प्रशंसति। नाम अपां संभरणमेव अन्येन रूपेणापि प्रशंसा क्रियते। योषा नाम अत्र अग्निः नाम वह्निरूपः इति नास्ति, किन्तु तेजोविशेषः इत्येव अर्थः। एवम् अपां नपात् इति समुद्रमध्ये तिष्ठति। एवम् नाम समुद्रादिषु तत्र मडवाग्निरूपेणापि अग्निस्तिष्ठति इति प्रसिद्धः एव अंशः। तत्र उदके एवम् अन्नाद्यहेतुत्वेन अपां संभरणं प्रशस्य इदानीं मिथुनरूपेण प्रशंसति। योषा उवा आपो वृषाग्निस्तन्मिथुनं प्रजननं मिथुनेनैवैनमे तत्प्रजननेन समर्थयति इति। नाम अपां स्त्रीरूपत्वम्, अग्नेः पुंरूपत्वम्। अतः अपस्संभृत्य तत्र अग्नेः स्थापनेन मिथुनं सम्पद्यते। तच्च मिथुनं पुत्रपौत्रादिरूप प्रजनन हेतुर्भवति। अतः तादृशम् अग्निम् आराध्य यजमानोऽपि प्रजायुक्तः भवति इति अभिप्रायो गम्यते। एवं लिङ्गोपजीवनेन प्रशंसां कृत्वा अपशब्दार्थ पर्यालोचनेन पुनः प्रशस्यते। तत्र अद्भिरुवा इदग् सर्वमाप्तमद्भिरेवैनमे तदाप्त्वा धत्ते तस्माद्वा आपः संभरति। नाम सर्वमिदं जगत् अद्भिः खलु आप्तम्, अतः आपनशीलाभिः अद्भिः अग्निं समर्थयति। तेन तादृश अज्ञाराधकस्य यजमानस्यापि सर्वाप्तिर्भविष्यति इति अत्र अभिप्रायः। सर्वमाप्नोति तादृशः यजमानः सर्वमाप्नोति, इष्टं सर्वमाप्नोति इति अभिप्रायः गम्यते। ततः इदानीम् एवं जलसंभरणं प्रशस्य तदनन्तरं हिरण्यसंभरणं विधाय तत्र प्रशंसा उच्यते। अथ हिरण्यग् संभरति इति। तत्र आयतने हिरण्यं संभरेत् इति भावः। तत्र हिरण्यस्य अग्निसम्बन्धित्वं विशदयति। अग्निर्हवा आपोभिदध्यौ मिथुन्येनास्यामिति
ताः सम्बभूव तासु रेतः प्रसिषे च तद्धिरण्यं तस्माद्धिरण्यमग्निसङ्काशमग्नेर्हि रेतः। अयमत्र अभिप्रायः। अग्निः अभ्युक्षणाद्भिः स्त्रीरूपाभिः मिथुनी स्यामिति अभिध्यातवान्। तथा मिथुनीभूतस्य अग्नेः रेतः प्रसिषे च तद्रेतः एव हिरण्यमभवत्। अत एव हिरण्यम् अग्निसङ्काशम् अग्नेः सदृशमेव उपलभ्यते इति। एवञ्च हिरण्यम् अप्सु उपलभ्यते इत्यपि प्रतिपाद्यते। नाम यतः अग्नेः रेतः अप्सु प्रसिषे च, अग्निः स्वरेतसम् अप्सु यतः प्रसिषे च, अतः अप्स्वपि हिरण्यं लभ्यते इति तत्र प्रतिपाद्यते। यस्मात् अग्निना स्वरेतसि अप्सु निषिक्ते हिरण्यम् उत्पन्नम्, अतः अप्स्वपि हिरण्यं लभते इति तत्र वाक्यस्य अर्थः। हिरण्यकारः अप्स्वेव तत् पुनन्ति, तप्तीभूतस्य हिरण्यस्य अप्सु निक्षिपन्ति इति अभिप्रायः। नाम वाक्यमेवमस्ति, तस्मादेनमप्स्वेवानुविन्दन्त्यप्सु अप्सु अप्सु पुनन्त्यप्सु ह्येन प्रासिञ्चत् इति। तेन इदं सर्वं ज्ञायते। अयं विषयः वाल्मीकिरामायणे बालकाण्डे विश्वामित्रेण रामलक्ष्मणयोः उपदिष्टायां कुमारोत्पत्त्याख्यायिकायामपि दृश्यते। तत्र अग्निः शिवस्य वीर्यं धृत्वा गङ्गायां प्रसिषे च, तदा गङ्गा तां तेजसं तत् तेजसं सोढुमशक्ता सती हिमवत्पर्वतस्य उपत्यकाप्रदेशे त्यक्तवती। ततः हिरण्यं ताम्रं त्रपु सीसमित्यादयो धातुविशेषाः उत्पन्नाः इति तत्र रामायणे प्रतिपादितो दृश्यते। हिरण्यसंभरणस्य प्रयोजनमुच्यते। अथ यशो देवरेतसग्हि यशसैवैनमेतत् समर्थयति इति। उक्तरीत्या हिरण्यं देवरेतसमिति कृत्वा तद् यशोरूपं भवति। तथा च हिरण्यसंभरणेन तत्र आधास्यमानम् अग्निं यशसा समृद्धं करोति। तादृशमग्निम् आराध्य यजमानोऽपि यशसा समृद्धो भवति इति आशयः। किञ्च हिरण्यसंभरणेन अग्नेः कृत्स्नत्वमपि प्रतिपाद्यते। तथा हि सरेतसङ्कृत्स्नमग्निमाधत्ते तस्माद्धिरण्यं संभरति इति। अत्र हिरण्यस्य संभरणाभावे हि रेतसः अन्यत्र स्थितत्वात् तद्रहितः आहितः अग्निः अकृत्स्नः भवति। तस्मात् हिरण्यं संभरेत्। तत्संभरणे तु सरेतसः कृत्स्नो भवति, तस्मात् हिरण्यं संभरेत् इति अर्थः गम्यते। एवं हिरण्यसंभरणं तस्य प्रयोजनं च प्रतिपाद्य सम्प्रति ऊषाणां संभरणं विधत्ते। तथा हि अथोषां संभरति इति। ऊषाणां पशुरूपत्वं प्रतिपाद्य तत् समृद्धिहेतुत्वेन प्रशंसति। तथा हि असौह वै द्यौरस्यै पृथिव्यै पशून् प्रददौ त ऊषास्तस्माद्यत्रोषरं तत्पशव्यमाहुः साक्षाध्येते पशवो यदूषाः पशुभिरेवैनं तत् समर्थयति इति। अत्र ऊषशब्देन क्षारमृत्तिका विशेषः उच्यते। तत्र क्षारमृत्तिकासु बहवो भेदाः सन्ति। यासु मृत्तिकासु लवणप्रभावः अधिकं भवति ता एव क्षारमृत्तिकाः इत्युच्यन्ते। तासु कश्चन क्षारमृत्तिका विशेषः अत्र उच्यते। तत्रत्य लवणप्रभावात् पशवः तादृशं स्थानमासाद्य लिहन्ति, लेढुमिच्छन्ति। किञ्च अत्र सः मृत्तिका विशेषः द्युलोकेन पृथिव्यै दत्तः, नाम द्युलोकात् पृथिव्यां पतितः इत्ययं विषयः ज्ञायते। तेन प्रकृते अज्ञायतने तादृशं क्षारमृत्तिका विशेषं संभरेत् यः पशवः लेढुमिच्छन्ति, अपि च द्युलोकात् पृथिवीं प्राप्य अत्र प्रतिष्ठितः मृत्तिका विशेषः या वर्तते सः इति। इदानीं सम्प्रति याज्ञिकाः ऊषशब्देन चौडुनेला इति तेलुगु भाषायां प्रसिद्धमस्ति, तादृशां मृत्तिकां स्वीकुर्वन्ति। तत्र लवणप्रभावः अधिकं भवति, तेन तत्र बहवो वृक्षाः न प्ररोहन्ति। ह्यस्तन द्वितीय सत्रे तत्र केचन शिवशङ्कररेड्डी महाभागाः ते इमं विषयं तत्र प्रतिपादितवन्तः। नाम लवणाम्भसा युक्तासु मृत्तिकासु वृक्षाः न प्ररोहन्ते इति। प्रकृते कण्डिकार्थस्तु यतः पृथिव्यै द्युलोकेन इमे पशवाः
इमे पशवः ऊषाः दत्ताः तस्मात् तत्सम्बन्धी ऊषरं नाम ऊषयुक्तं स्थानं पशुभ्यो हितम् इत्याहुः। उक्तरीत्या पशुरूपत्वात् तस्याः मृत्तिकायाः सम्भरणेन तत्र आधास्यमानम् अग्निं पशुभिः समृद्धं करोति। तादृशस्य अग्नेः आराधनेन यजमानः अपि पशुसम्पत्तिं लभते इत्यर्थः गम्यते। पश्चात् द्यावापृथिव्योः रसत्वेन ऊषां प्रशंसति तथा हि स वा एषो मुष्याद् स वा एषो मुष्यादिवो रसस्सोऽस्यां पृथिव्यां प्रतिष्ठितस्तमनयोर्द्यावा पृथिव्यो रसं मन्यन्ते नयोर्रेवैनं तद्द्यावा पृथिव्यो रसेन समर्थयति इति। इदं च स्पष्टम् अवगम्यते यत् ऊषाः दिवः द्युलोकस्य रसः सः अस्यां पृथिव्यां प्रतिष्ठितः तेन एते द्यावा पृथिव्योरुभयोरपि रसं मन्यन्ते। अतः तत्र अग्नेराराधनेन नाम तत्र आधास्यमानस्य अग्नेः आराधनेन तम् अग्निं द्यावा पृथिव्योः रसेन समृद्धं करोति। तेन आधानेन तेन तदग्न्याराधकस्यापि तादृशं प्रयोजनं सिद्ध्यति इति ज्ञायते। किञ्च एतेषाम् ऊषाणां प्रशंसा तैत्तिरीयब्राह्मणे अपि दृश्यते। तथा हि ऊषान् निवपति तत्र मन्त्रः स्वरः अत्र नास्ति महोदय प्रजननम् इत्यादिना तत्र भाष्यकारैरेव मुच्यते पशवः ऊषरक्षेत्रोत्पन्नं तृणादिकं रसान्तरयुक्तत्वात् आदरेण भक्षयित्वा पुष्टाः सन्तः अपत्यान् उत्पादयन्ति। तस्मात् ऊषाः लवणाम्भसा मिश्रिताः भूम्यवयवाः इति यावत्। सैषा पुष्टिः प्रजननं च तस्मात् ऊषनिवापनेन तदुभयप्राप्तिः। संज्ञाने प्रदेशे एव इदानीम् ऊषाणाम् अग्निसम्बन्धित्वं तैत्तिरीयब्राह्मणे एव प्रतिपादितमस्ति तदेव उच्यते। तत्र भाष्यमुच्यते संज्ञाने प्रदेशे एव अग्निः आहितो भवति। तत्र एतच्च ऊषरक्षेत्रं संज्ञानं भवति यतः पशवः आघ्राणेन तत् संस्थानं जानन्ति। तस्मात् ऊषाः आधानस्य स्थाने निवपनीयाः इति। तेन ऊषाणाम् अग्निसम्बन्धित्वमपि ज्ञायते। तदनन्तरं तत्र ऊषाणां द्यावापृथिव्योः रसत्वं प्रतिपादयितुं काचन आख्यायिका अपि ब्राह्मणे दृश्यते। तत्र आख्यायिकां किञ्चित् स्वभाषया एव अत्र अहं वदामि। तथा हि तत्र सृष्टिकाले अन्तरिक्षलोकेन अव्यवहिते द्यावापृथिवी तथा प्राणिनाम् अवकाशार्थम् ईश्वरानुज्ञया वियोगं गते। तत्र वियोगकाले स्नेहातिशयात् परस्परम् आवयोर्यज्ञयोग्यं यत् सारं तत् सहैव तिष्ठतु इति अब्रूताम्। तदा अमुष्याः दिवः सम्बन्धी यत् यज्ञीयं सारं तदस्यां पृथिव्यां स्थापितम्। एवमेव पृथिव्यां यद् यज्ञीयं सारं तद् दिवि स्थापितं। पृथिव्याम् ऊषाः ये दृश्यन्ते ते एव द्युलोकस्य यज्ञीयं सारम्। तथैव चन्द्रमसि यत् कृष्णरूपं दृश्यते तत् पृथिव्याः सारम्। अतः आधानकाले ऊषान् सम्भरन् चन्द्रगतं कृष्णरूपमपि ध्यायेत् इति तत्र तैत्तिरीयब्राह्मणे प्रतिपादितं। तेन द्यावापृथिव्योः अग्निराहितो भवति इति। तेन काण्वशतपथस्य तैत्तिरीयब्राह्मणस्य च द्यावापृथिव्योः रसत्वप्रतिपादने एकवाक्यता गम्यते। एवं ऊषाणां सम्भरणं तत् प्रयोजनं च प्रतिपाद्य सम्प्रति आखूत्कीर्णमृत्तिकायाः सम्भरणं विधत्ते। आखुः नाम कश्चन मूषकजातिविशेषः। स च भूमिम् अधोधः उत्कीर्य तत्रैव चरति। तदाह अथाखुकरीषग् सम्भरति। ततः पश्चात् आखूनां पृथिवी सारज्ञत्वं प्रतिपाद्यते। आखुभिः उत्कीर्णायाः मृत्तिकायाः पृथिवीरसत्वं प्रतिपादयति च। तथा हि आखवोह वा अस्याः पृथिव्या रसं विदुः तस्माद्यदधोध एव चरन्तः पीविष्टास्तेह यत्र यत्रास्या रसस्ततस्ततो हैतदुत्किरन्ति इति। नाम आखवः पृथिव्याः रसं जानन्ति, पृथिव्याः सारं जानन्ति। अतः यत्र तत् सारं निक्षिप्तं
तत्रैव ते नाम पांसून् उत्कीर्य तत्रैव चरन्ति इति तत्र प्रतिपाद्यते। अयञ्च विषयः तैत्तिरीयब्राह्मणे अपि उच्यते। अग्निर्देवेभ्यो निलायत नाम आखूत्कीर्णमृत्तिकायाः अग्निसम्बन्धित्वं प्रतिपादितुं तत्र इयम् आख्यायिका उच्यते। नाम आखुः यः कदाचित् अग्निः देवेभ्यः निलाय आखुरूपं स्वीकृत्य पृथिवीं खनित्वा तत्र अधोधः एव चरन्ति स्म इत्येवं रूपेण तत्र काचन आख्यायिकाम् उक्त्वा अतः अग्निसम्बन्धित्वम् आखूत्कीर्णैः पांसुभिः वर्तते इति आखूत्कीर्णानां पांसूनां वर्तते इति तत्र प्रतिपादितम्। एवम् आखूत्कीर्णमृत्तिकायाः सम्भरणं नाम तत्र आखूत्कीर्णमृत्तिकायाः सम्भरणेन किं प्रयोजनम् इत्युक्तौ रसेन समर्धयति इति ब्राह्मणम् उच्यते। नाम पृथिव्या रसेन अग्निं समर्धयति तादृश नाम पृथिवी सारं यदस्ति तद् अग्निना संयुक्तं सत् किञ्चित् फलम् उत्पादयति तत् फलं यजमानस्य भवति इति आशयः। एवम् आखूत्कीर्णमृत्तिकायाः सम्भरणं विधाय तत्र प्रयोजनं च उपवर्ण्य सम्प्रति शर्कराणां सम्भरणं विधत्ते। तत्र अथ शर्करा सम्भरति इति नाम मृन्मिश्रिताः सूक्ष्मपाषाणाः अत्र शर्करा शब्दवाच्याः। एतेषां सम्भरणे प्रयोजनं दार्ढ्यमिति इतिहासमुखेन प्रदर्शितं। तत्र खण्डिकाम् अनुक्त्वा साक्षात् इतिहासः एव मया स्ववाक्यैः प्रतिपाद्यते। कदाचित् देवाः असुराश्च युद्धाय सन्नद्धाः आसन्। तदा इयं पृथिवी भयेन कम्पिता सती उभयोः पार्श्वे जगाम। देवानां पार्श्वे असुराणां च पार्श्वे जगाम। किन्तु असुराणां पार्श्वे यदा जगाम तदा किं जातमिति ब्राह्मणे न दृश्यते। केवलं देवानां पार्श्वे यदा जगाम तदा देवैः किमुक्तम् इत्यादिकमेव अत्र अस्ति। तदा देवाः पृथिवीमेव ऊचुः इमां पृथिवीम् अकम्पिताम् अशिथिलां स्थिरां कृत्वा अस्यां पृथिव्यां गार्हपत्याहवनीयाग्न्योः आधानं कृत्वा शत्रुभूतान् असुरान् भागरहितान् करिष्यामः इत्युक्त्वा तत्र पृथिव्याः पूर्वोक्तरीत्या दार्ढ्याय तस्याः परितः शर्कराः स्थापितवन्तः। नाम मृन्मिश्रित पाषाणखण्डविशेषाः ते एव तत्र स्थापयित्वा तत्र पृथिवीं दृढी नाम तत्र पृथिवी दृढा सम्पन्ना एवम् अनेन करणेन तत्र अग्नि आधाय शत्रुभूतान् असुरान् निरभजन् नाम तेषां भागरहितं यथा भवति तथा कृतवन्तः। अतः अग्न्यायतनेषु शर्करान् संभृत्य तत्र अग्न्याधानं क्रियते चेत् तर्हि यजमानोऽपि शत्रून् भागरहितान् कर्तुं शक्नोति इति अभिप्रायः अत्र ब्राह्मणे उपदिष्टः। इत्येवम् अग्न्याधाने सम्भ्रियमाणानां सम्भाराणां विधानेन साकं तेषां प्रशंसां कुर्वन्त्या श्रुत्या तेषां सम्भाराणां वैज्ञानिकाः अंशाः प्रतिपादिताः। तथा हि हिरण्यस्य अग्निरेतसत्वं नाम हिरण्यस्य उत्पत्तिः कथं जातम् इति प्रतिपादितं। जले अपि हिरण्यस्य लाभः नाम जले अपि हिरण्यं लभ्यते इति विषयमपि प्रतिपादितम्। एवञ्च ऊषरक्षेत्रगतानां तृणादीनाम् अदनस्य पशूनां पुष्टिहेतुत्वं तदपि प्रतिपादितम्। एवञ्च आखुनामकस्य मूषकजातिविशेषस्य पृथिवीरसज्ञत्वं ते पृथिवीरसं जानन्ति पृथिवीसारं जानन्ति इति विषयमपि तत्र प्रतिपादितम्। आखूत्कीर्णमृत्तिकायाः पृथिवीसारत्वम् आखूत्कीर्णा या मृत्तिका तस्यां पृथिवीसारम् अधिकं दृश्यते इत्यपि तत्र प्रतिपादितम्। एवञ्च शर्कराणां दार्ढ्यहेतुत्वं शर्करा यत्र यत्र भवति तत्र दृढतया तत्र अस्माकं दार्ढ्यं लभ्यते इत्याशयः। एवं काण्वशतपथे तैत्तिरीयब्राह्मणे च एतेषां सम्भाराणां प्रसङ्गो लभ्यते इत्युक्त्वा अवकाशं दत्तवद्भ्यः अध्यक्षेभ्यः नमस्कारान् कृत्वा विरमामि। यद्यस्ति सौष्ठवं किञ्चित् गुरोरेव ममेहन यद्यस्त्यसौष्ठवं तत्तु ममैवेति च मे मतिः। हरि ओम्।